यज्ञेश्वर भगवान की जय। भूर्भुवस्वरं शांति। समझलो भूर्भुवस्वरमित्यग्निं प्रतिष्ठाप्य ब्रह्मभूर्भुवस्वरम् आनीय पात्रे अक्षतोदकन्निनि आनीय अक्षतोदकन्निनि या उत्तरेण पूर्वेण वा अन्यत्र वृद्ध्यात् एद्धर्मिध्यते अग्निमिध्वा ओम चत्वारं गात्र्यास्य पादाद्वे शीर्षस्थहस्तासस्य त्रिराबुद्धोर्भोरोर्वीन महादेवमर्त्यागमाविवेश सप्तहस्तशतशृंग सप्तजिह्वोद्शीर्षकः कृपाद्ब्रह्मवदनादिरादिरवेश्वरः प्रदक्षिणहस्ताय सेवक्तरन्नभूमिश्रवणं भजनं वामेर्घृतवातन्दुधारवन्न मेघारोणिञ्जदापत्यं गौरवन्नं वहजसा आत्माभिमकनादेन देवं जाये तदाधरम् एसिक देवप्रतिजातिसर्गर्भोऽन्धः सविदायातिशरप्रजन्मगाः हे प्राण भगाग्ने बाबा हे प्राण भगाग्ने बाबा अभिमका भव सुभगा भव सुप्रथमा भव वरवा भव हविर्ग्रहणावृग्रहणावम् प्रेरयतजगत्परगवत्परान्यनमास्महे आलम्बर्भ्य ओम राहाय नमः ओम राधरे नमः ओम कृष्णार्पणे नमः ओम देवभगवाय नमः ओम शत्रुघ्नाय नमः ओम वैश्वानराय नमः ओम जातवेदसे नमः नमः साधु दक्षिणतः एवदन्मुग्धाने त्रिभुजाद्यस्थाल्ये प्रोक्षणपूर्णभागेष्वत्राणि प्रवृत्ति गोदर्भौ
షణ్యావధాయ ప్రోక్ష్య అవి కూడా ఆజ్యం విలాప్య హలో ఉదీచః అంగార అనిరోహ్య ते स्वाज्यम् अधिश्रित्य ज्वलतातृणेन अधोगामिन्यादीत्या आद्ये प्रतिफलीकृत्य
వివర్జ్వలితేన విస్పర్యజ్ఞ కృత్వా ఆజ్యం ఉదగతు వాస్య అంగారాన్ వర్చేహ్యా ఉదగ్రాభ్యాం పవిత్రాభ్యాం एवं त्रिः पवित्रग्रन्थिं विस्रस्य प्रक्षाल्य अप उपस्पृश्य पवित्रगन्धं विस्रस्य प्रक्षाल्य अप उपस्पृश्य प्रागग्रमग्नो पवित्रे अनुप्रहरति वामदक्षिणहस्ताभ्यां शुक्श्रुवावग्नो प्रजदभ्या ग्रहीसंवृत्य श्रोरङ्करेरन्तरतोऽभ्यागारं सर्वतो बिलमभिसमाहारं मूलेर्दण्डं गुहेनग्रेरन्तरतोऽभ्यागारं प्राचीं मध्येर्बाह्यतः प्रतीचीं मूलेर्दण्डं पुनः प्रदितप्या प्रोक्ष्या श्रद उत्तरतोऽनुधाय दक्षिणतः स्पृश्य अग्नो प्रहरति अय्या हेलो विध्वनादाय परिधीन् परिदधाति अस्याद् तविष्टं पश्चाद् दक्षिणतो नियागोजं दीर्घो निष्ठगो हरस्वमुत्तरतः उदगाग्रौ मध्यमौ आगारसमिदावादधाति आग्नेयामि तदामैशान्याम् इध्वमलङ्कृत्य स्वयमलङ्कृत्य ब्रह्माणमलङ्कृत्य श्रुवेण इध्वमभिघार्य मूलमत् अधेरण्यस्य अनवधेरण्यस्य सरस्वतेरण्यस्य देवसरुदप्रसुवा ओम चत्वारङ्गात्रयस्य पादाद्वे शीर्यतः संकल्पिता महारुद्रपुरस्सर शतचण्डीयाग सहित सुदर्शन संकल्पित सहस्रमोदक तत्तदेवता होमे कर्मणि ब्रह्मन् इध्मानाथास्ये आधक्स्वा प्रक्षेपणमुहूर्तोऽस्तु किञ्चिदुत्थाय श्रुवेणाज्यमादाय सृजि सम्पूर्य
गौरहोम यज्ञे स्वाहेत्युत्तरपूर्वार्धे जुहोति अग्नये स्वाहा अग्नये नमः एकं द्वे त्रीणि चत्वारि सोमाय स्वाहेति दक्षिणपूर्वार्धे जुहोति सोमाय स्वाहा सोमाय नमः एकं द्वे त्रीणि चत्वारि अग्नये स्वाहेति मध्ये अग्नो जुहोति अग्नये स्वाहा अग्नय इदन्न मम एकन्वे त्रीणि चत्वारि समं पूर्णेन धवदेशं प्रधानाज्याहुतिर्हुत्वा चंडिका परमेश्वर्याय नमः पुनः एकन्वे त्रीणि चत्वारि उदयं गोवादृषण्णदृष्णदः हर्यः उदयं विस्माभूतान् गोविन्द पराय वरुजाय परमात्मने परकर्म मंत्रेन्द्र तंत्र औषधस्त्राणि मोदय मोदया जालापरिदाय सर्वदृक्षापरकराय वट परब्रह्मणे वृंजोदयाचारं वट स्वाहा स्वाहा लहाजग्रहणाय तन्नमः हेलो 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 ओम देवसवितः प्रसवयज्ञपतिं भगाय निर्योगं धर्वः केदभोः केदन्नः पुनादवादस्पतिर्वाण मध्यस्पदातिनः स्वाहा चतुष्षष्टि योगिनी देवता भेद नमः स्वाहा याजमणयात्वामौ सराजगे सदाधा तेजमानभिर्भिः अहेडमानावरणेह वोज्जरजगो
హలో హలో విష్ణు గారు, హర్షవర్ధన్ గారు, ప్రసాద్ గారు, మీరు ముగ్గురు కాస్త ఇక్కడ రావాలి. మీరిద్దరు అన్నతమ్ములు. ప్రసాద్ గారు కూడా, విష్ణువర్ధన్ గారు. శ్రీకాంత్, విజయ్. జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పదాన శృణ్వన్నోతిభిः సేద సాదనం. విష్ణవే నమః. ఇప్పటి వరకు వైశ్వానర సూక్తముతోటి అగ్నిమథనము, అగ్నిని వెలిగించడము, శాస్త్రీయంగా వెలిగించి యాగశాల చుట్టూ ప్రదక్షిణ గావించి యాగశాలలో ఉన్నటువంటి 4 ద్వారాలకు పూజించి షోడశ స్తంభ పూజ నిర్వహించి ఇప్పుడు సహస్రమోదుక గణపతి హోమం, అందరికీ కూడా ఆ లక్ష్మీ గణపతి యొక్క సంపూర్ణమైనటువంటి అనుగ్రహం ఉండాలి అని చెప్పేసి అందరూ మనస్ఫూర్తిగా నమస్కరించుకొని ఓం లక్ష్మీ గణపతయే నమః, ఓం లక్ష్మీ గణపతయే నమః అంటూ ఒక 15 నిమిషాలు స్వామివారికి నామస్మరణ చేస్తూ ఉండండి. ఇంకొక 30 నిమిషాల్లో ఈ యొక్క హోమ కార్యక్రమం పూర్తవుతుంది. ఆ తర్వాత చిన్నారి తరుణి మనందరి ముందు అమ్మవారికి నృత్య సేవ చేయడానికి చాలా దూరం నుండి ఒకే ఒక్క పిలుపుతోటి వారి యొక్క అమ్మా నాన్నని ఒప్పించి మెప్పించి ఇక్కడ అమ్మవారిని మెప్పించడానికి ఇక్కడ దాకా వచ్చారు. ఒక్కసారి అందరూ కూడా గట్టిగా కరతాళ ధ్వనులతో అమ్మాయిని ఆహ్వానించవలసిందిగా కోరుచున్నాము. అందరూ లక్ష్మీ గణపతయే నమః అంటూ మనస్ఫూర్తిగా జపం చేస్తూ ఉండండి. ఒక 20 నిమిషాల నుండి 30 నిమిషాలలో హోమ కార్యక్రమం పూర్తి అవుతుంది. ఓం గణానాన్త్వా గణపతిగం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పదాన శృణ్వన్నోతిభిశ్చేదసాదనం ప్రణో దేవీ సరస్వతీ వాజేభిర్వాజినీవతి ధీనామవిత్రియవతో గురుర్బ్రహ్మా గురుర్విష్ణు గురుదేవో మహేశ్వరః గురుః సాక్షాత్ పరం బ్రహ్మ తస్మై శ్రీ గురవే నమః. శ్రీ మహాగణాధిపతయే నమః. సరస్వత్యై నమః. శ్రీ గురుభ్యో నమః. హరి ఓం. లక్ష్మీ గణపతయ నమః అంటూ మనస్ఫూర్తిగా అందరూ నిటారుగా కూర్చోండి. ఒక 10 నిమిషాల పాటు లక్ష్మీ గణపతయే నమః అంటూ మనస్ఫూర్తిగా నామస్మరణ చేస్తూ మీ అందరి వంతుగా మేము ఇక్కడ చేస్తున్నాం. ఇది మా కొరకు చేసేది కాదు, మీ కొరకు చేసేది కాదు, మనందరి కొరకు చేసేటువంటి కార్యక్రమం కాబట్టి అందరూ కూడా నామస్మరణ చేస్తూ ఉండండి. ఓం భద్రం కర్ణేభిః శృణుయామ దేవాః భద్రం పశ్యేమాక్షభిర్యజత్రాః శ్రీరంగే స్తుష్టువాగుంసస్తనోభిః విషేమ దేవహితం యదాయుః స్వస్తి న ఇంద్రో వృద్ధశ్రవాः స్వస్తి నః పూషా విశ్వవేదాः
स्वस्ति नस्तार्क्ष्योरिष्टनेमिः स्वस्ति न बृहस्पतिर्दधातु ॐ शान्तिः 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 ॐ लं नमस्ते गणपतये त्वमेव प्रत्यक्षं त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं स्वाहा ॐ अर्थं वच्मि सत्यं वच्मि स्वाहा ॐ अवत्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवामोचानमोशिष्यम् अवपश्चात्तात् अवभ्रष्टात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि नमन्तात् स्वाहा ॐ त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि स्वाहा ॐ सर्वं जगदिदं तत्त्वजायते सर्वं जगदिदं तत्तिष्ठति सर्वं जगदिदं वेदयमेष्यति सर्वं जगदिदं वे प्रत्येति त्वं भूमिरापोर्लोनिलोनभः त्वं चत्वारि वाक्पदानि स्वाहा ॐ त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यचन्द्रमास्त्वं ब्रह्मपूर्वस्वरों स्वाहा ॐ गणाधिं पूर्वमुच्चार्य वरणाधिं तदनन्तरम् अनुस्वारः प्रतरः अर्धेन्द्रहृदं कारेण रद्धम् एतत् मनस्तुरूपम् अकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चाञ्चरूपम् बिन्दुरुत्तररूपम् नादसन्धानम् संहितासन्धिः शैशागणेश विद्या गणकर्षिः निषिद्धगायत्री छन्दः गणपतिर्देवता ॐ गङ्गणपतये नमः स्वाहा एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् स्वाहा एकदन्तं चतुर्हस्तं पादमं गुरुधारणं रतं च वरदं हस्ते बिभ्राणं मूर्खध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवासं रक्तगन्धालिप्ताङ्गं रक्तपुष्पैः सुपूरितं भक्तानुकम्पेन देवं जगत्कारमच्युतम् आविर्भूतं सृष्ट्यादौ प्रकृतेत् पुरुषात् परम् एवं ध्यायति सुयोगी योगिनां वरस्वाहा नमो व्राजपतये नमो गणपतये नमः प्रमथपतये नमस्ते लम्बोदराय एकदन्ताय विघ्नविनाशिने शुभस्ताय श्रीवरदमूर्तये नमो नमः स्वाहा महागणपतये नमः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षत्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं स्वाहा ॐ अर्थं वच्मि सत्यं वच्मि स्वाहा ॐ अवत्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवामोचानमवशिष्यम् अवपश्चात्तात् अवभ्रष्टात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि नमन्तात् स्वाहा ॐ त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि स्वाहा सर्वं जगदिदं तत्त्वजायते सर्वं जगदिदं तत्तिष्ठति सर्वं जगदिदं लयमेष्यति सर्वं जगदिदं तैः प्रत्येति त्वं भूमिरापोर्लोनिलोनभः त्वं चत्वारि वाक्पदानि स्वाहा त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यचन्द्रमास्त्वं ब्रह्मपूर्वस्वरों स्वाहा गणाधिं पूर्वमुच्चार्य वर्णाधिं तदनन्तरम् अनुस्वारः प्रतरः अर्धेन्द्रहृदं कारेण रद्धम् एतत्त्वमनुस्वरूपम् गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चाञ्चरूपम् बिन्दुरुत्तररूपम् नादसन्धानम् संहितासन्धिः शैशागणेश विद्या गणकर्षिः निषिद्धगायत्री छन्दः गणपतिर्देवता ॐ गङ्गणपतये नमः स्वाहा एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् स्वाहा एकदन्तं चतुर्हस्तं पादमं गुरुधारणं रतं च वरदं हस्ते बिभ्राणं मूर्खध्वजं रक्तं लम्बोदरं शोभकर्णकं रक्तवासं रक्तगन्धालिप्ताङ्गं रक्तपुष्पैः सुपूरितं भक्तानुकम्पितं देवं जगत्कारमच्युतम् आविर्भूतं सृष्ट्यादौ प्रकृतेः पुरुषात्परम् एवं ध्यायति सुयोगी योगिनां वरस्वाहा नमो व्राजपतये नमो गणपतये नमः प्रमथपतये नमस्ते लम्बोदराय एकदन्ताय विघ्नविनाशाय शुभस्ताय श्रीवरदमूर्तये नमो नमः स्वाहा ॐ लं नमस्ते गणपतये त्वमेव प्रत्यक्षमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं स्वाहा ॐ अलं वच्मि सत्यं वच्मि स्वाहा अवत्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम्
अवानुचानमोशिष्यम् अवपश्चात्ताद् अवपुरस्ताद् अवोत्तरात्ताद् अवदक्षिणात्ताद् अवचोर्ध्वात्ताद् अवाधरात्ताद् सर्वतो मां पाहि पाहि समन्तात् स्वाहा त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं चिदानन्दादियोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयो स्वाहा सर्वं जगदं तत्त्वधायते सर्वं जगदं तत्त्वतिष्ठति सर्वं जगदं त्रैलयमेष्टति सर्वं जगदं द्वैप्रत्येति त्वं भूमिरापोर्लोनिवानवः त्वं चत्वारि वाक्पदानि स्वाहा त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म पूर्वस्वरों स्वाहा गणाधिं पुरमुच्चार्य वर्णाधिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्द्रलसितं तारेण रुद्धम् एतत्त्वमनुस्वरूपं गकारपूर्वरूपं हवामध्यमरूपम् अनुस्वारश्चान्तिरूपं बिन्दरुत्तररूपं नादसन्धानं संहितासन्धिः सैषागणे विद्या गणगणतिः विशुद्धायत्रीछन्दः गणपतिर्देवता ॐ गणपतये नमः स्वाहा एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् स्वाहा एकदन्तञ्चित्रहस्तं पार्श्वं कृशधारिणं रथं च वरदं हस्ते रुद्राणं मोक्षकधरं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवासनं रक्तगन्धाललिप्ताङ्गं रक्तपुष्पैः सुभोजितं भक्तानुकम्प्यं देवं जगत्कारवक्षितम् आविर्भूतश्चादो प्रकृते पुरुषोत्तरम् एवं ध्यायति योग्यं सुयोगी योगिनां वरस्वाहा नमो प्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवदाय श्रीवरदमो स्वाहा त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं चिदानन्दाद्वयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयो स्वाहा सर्वं जगदं तत्त्वधायते सर्वं जगदं तत्त्वतिष्ठति सर्वं जगदं त्रैलयमेष्टति सर्वं जगदं द्वैप्रत्येति त्वं भूमिरापोर्लोनिवानवः त्वं चत्वारि वाक्पदानि स्वाहा त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वा योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मपूर्वस्वरूपं स्वाहा गणाधिं पुरमुच्चार्य वर्णाधिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्द्रलसितं तारेण रुद्धम् एतत्त्वमनुस्वरूपं गकारपूर्वरूपम् अकारमध्यमरूपम् अनुस्वारश्चान्तिरूपं बिन्दरुत्तररूपं नादसन्धानं संहितासन्धिः सैषागणेश विद्या गणकऋषिः निःश्रुतगायत्री छन्दः गणपतिर्देवता ॐ गणपतये नमः स्वाहा एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् स्वाहा एकदन्तञ्चित्रहस्तं पाशमं कृतधारिणं रथं च वरदं हस्ते रुद्राणमूलगध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवासदं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः भक्तानुकम्पितं देवं जगत्कारवच्छुतम् आविर्भूतं दृष्ट्यादो प्रकृतेः पुरुषोत्तरम् एवं ध्यायति योगिनां वरस्वाहा नमो प्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते लम्बोदराय एकदन्ताय विघ्नविनाशिने श्रीवरदमूर्तये नमो नमः स्वाहा ॐ लं नमस्ते गणपतये त्वमेव प्रत्यक्षत्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मा च नित्यं स्वाहा प्रथमस्मि सत्यमस्मि स्वाहा नमस्त्वं माम् अवतारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमोदिश्यम् अवश्चात्ताद् अवपुरस्ताद् अवोत्तरात्ताद् अवदक्षिणात्ताद् अवधूर्ध्वात्ताद् अवाधरात्ताद् सर्वतो मां पाहि पाहि समन्तात् स्वाहा त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयो स्वाहा सर्वं जगदं तत्त्वधायते सर्वं जगदं तत्त्वतिष्ठति सर्वं जगदं त्रैलयमेष्टति सर्वं जगदं द्वैप्रत्येति त्वं भूमिरापोर्लोनिवानवः त्वं चत्वारि वाक्पदानि स्वाहा त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मपूर्वस्वरूपं स्वाहा गणाधिं पुरमुच्चार्य वर्णाधिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्द्रलसितं तारेण रुद्धम् एतत्त्वमनुस्वरूपं गकारपूर्वरूपम् अकारमध्यमरूपम् अनुस्वारश्चान्तिरूपं बिन्दरुत्तररूपं नादसन्धानं संहितासन्धिः सैषागणेश विद्या गणकऋषिः निषद्गायत्री छन्दः गणपतिर्देवता ॐ गणपतये नमः स्वाहा एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् स्वाहा एकदन्तञ्चित्रहस्तं पाशमं कृशधारिणं रथं च वरदं हस्ते रुद्राणं मूलगध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवासदं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुभोजितं भक्तानुकम्पितं देवं जगत्कारनमस्कृतम् आविर्भूतं पुरुषोत्तरम् एवं ध्यायति योगिनं सुयोगी
योगिनां स्वाहा नमो राजपतये नमो गणपतये नमः प्रभुपतये नमस्ते लंबोदाय गन्धाय विघ्नविनाशिने शिवाय श्रीवरदमूर्तये नमो नमः स्वाहा ओम लम नमस्ते गणपतये त्वमेव प्रत्यक्षं त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलुमिदं ब्रह्मासि त्वं साक्षादात्मा च नित्यं स्वाहा वदं वच्मि सत्यं वच्मि स्वाहा अवत्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचारमोदिष्यम् अवस्ताताद् अवभ्रस्ताद् अवोत्तरात्ताद् अवदक्षिणात्ताद् अवचोध्वात्ताद् अवाधरात्ताद् सर्वतो मां पाहि पाहि समन्तात् स्वाहा त्वं वाङ्मयस्त्वं चिन्मयः त्वानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादिदेयसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि स्वाहा सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तिष्ठति सर्वं जगदिदं तैलेवेश्वरे सर्वं जगदिदं तै प्रत्येते त्वं भूमिरापो नलो निलोर्वः त्वं चत्वारिपदानि स्वाहा त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः महायोगिनोऽध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं स्वरों स्वाहा गणादि पूर्वोच्चारे वर्णादि तदनन्तरम् अनुस्वारपरतरः अर्थेन्द्ररचितं तारेन्द्रम् एततो वनस्वरूपं गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्तरूपं बिन्दुरूपं नादसन्धानं संहितासन्धिः सैषा गणेशविद्या गणकर्षिः निसृतगायत्री छन्दः गणपतिर्देवता ॐ गणपतये नमः स्वाहा एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् स्वाहा एकदन्तं चतुर्हस्तं पाशमं कृशधारिणं रञ्जवर्धं हस्तैर्बिभ्राणं मोषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवासुरं रक्तगन्धालिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्बिनं देवजगत्कारणमच्युतम् आविर्भूतं चतुष्टादो प्रकृतेः पुरुषात्परम् एवं ध्यायति योगे योगिनां वर स्वाहा नमो प्रातपतये नमो गणपतये नमः प्रभुपतये नमस्ते लम्बोदराय एकदन्ताय विघ्नविनाशने शिवदुताय श्रीवरदमूर्तये नमो नमः स्वाहा ओम लम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्पितं ब्रह्मासि त्वं साक्षात् साक्षादात्मा च नित्यं स्वाहा कृतं वच्मि सत्यं वच्मि स्वाहा अवत्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुजानमवशिष्यम् अवपश्चात्ताद् अवपरस्ताद् अवोत्तरात्ताद् अवदक्षिणात्ताद् अवतोर्ध्वात्ताद् अवाधरात्ताद् सर्वतो मां पाहि पाहि समन्तात् स्वाहा त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादिदेयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि स्वाहा सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तिष्ठति सर्वं जगदिदं तैलेवेश्वरे सर्वं जगदिदं तै प्रत्येते त्वं भूमिरापो नलो निलोर्वः त्वं चत्वारिवाक्पदानि स्वाहा त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनोऽध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं ब्रह्मभूर्भुवस्वरं स्वाहा गणादि पूर्वोच्चारे वर्णादीं तदनन्तरम् अनुस्वारपरतरः अर्थेन्द्रलसितं तारेण रुद्धम् एतत्त्वमनस्वरूपं गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्यरूपम् बिन्दुरुत्तररूपं नादसन्धानं संहितासन्धिः सैषा गणेश विद्या गणकर्षिः निजुद्गायत्री छन्दः गणपतिर्देवता ॐ गणपतये नमः स्वाहा एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् स्वाहा एकदन्तं चतुर्हस्तं पाशमं कृशधारिणं रञ्जवर्धं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवासं रक्तगन्धालिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्बिनं देवं जगत्कारणमच्युतम् आविर्भूतं चतुष्टादो प्रकृतेः पुरुषात्परम् एवं ध्यायति नित्यं सयोगे योगिनां वर स्वाहा नमो प्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवदुताय श्रीवरदमूर्तये नमो नमः स्वाहा ॐ लं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्पितं ब्रह्मासि त्वं साक्षादात्मा च नित्यं स्वाहा वृतं वच्मि सत्यं वच्मि स्वाहा अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुजानमवशिष्यम् अवपश्चात्ताद् अवपुरस्ताद् अवोत्तरात्ताद् अवदक्षिणात्ताद् अवचोध्वात्ताद् अवाधरात्ताद्
सर्वतो मां पाहि पाहि समन्तात् स्वाहा त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वप्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि स्वाहा सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्वो तिष्ठति सर्वं जगदिदं त्रैलमेष्यति सर्वं जगदिदं वै प्रत्येति त्वं भूमिरापणोलभः त्वं चत्वारिवाक्पदानि स्वाहा त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थितो नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनोऽध्यायं नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरो स्वाहा गणादीं पूर्वमुच्चार्य वर्णादीं तदनन्तरम् अनुस्वारः प्रतरः अर्धेन्द्रसिद्धं तारेणर्थम् एतत्त्वमनस्वरूपं गकारः पूर्वरूपम् अकारमध्यमरूपम् अनुस्वारस्यादिरूपं बिन्दुरुत्तररूपं नादसन्धानं संहितासन्धिः सैजागने दिव्या गणऋषिः निःश्रुतगायत्री चण्डः गणपतिर्देवता ॐ गणपतये नमः स्वाहा एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् स्वाहा एकदन्तं सिद्धहस्तं बाधमं कुलधारणं प्रदञ्चवरदं वस्तेरुभ्यानं मूलकध्वरम् अट्टं लम्बोदरं पूर्वकर्णकं रक्तवासं रक्ताङ्गालिप्ताङ्गं रक्तपुष्पैः सुपूरितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतनुश्चादप्रकृतेः पुरुषात्परम् एवं ध्यायति योगिं योगिनां वरस्वाहा नमो व्रातपतये नमो गणपतये नमः प्रणवोदये नमस्ते अस्तम्भोगाय गन्धाय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः स्वाहा ओम लम नमस्ते गणपतये त्वमेव प्रत्यक्षं तमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्तासि नित्यं स्वाहा ह्रं वच्मि सत्यं वच्मि स्वाहा अवत्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुजानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवदोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् स्वाहा त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि स्वाहा सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्वो तिष्ठति सर्वं जगदिदं त्रैलमेष्यति सर्वं जगदिदं वै प्रत्येति त्वं भूमिरापणोलभः त्वं चत्वारिवाक्पदानि स्वाहा त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थितो नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनोऽध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं नमस्त्वं ब्रह्मभूर्भुवस्वरों स्वाहा गणादीं पूर्वमुच्चार्य वर्णादीं तदनन्तरम् अनुस्वारः प्रतरः अर्धेन्द्रसिद्धं तारेणर्थम् एतत्त्वमनस्वरूपं गकारः पूर्वरूपम् अकारमध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादसन्धानं संहितासन्धिः सैजागणेशविद्या गणगर्जिः निःश्रुतगायत्री चण्डः गणपतिर्देवता ॐ गं गणपतये नमः स्वाहा एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् स्वाहा एकदन्तिर्हस्तं बाणं कुलधारणं प्रदञ्चवरदमस्तेरुभ्यानं मूलकध्वरं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवासं रक्तगन्धालिप्ताङ्गं रक्तपुष्पैः सुपूरितं भक्तानुकम्पितं देवं जगत्कारणमच्युतम् आविर्भूतं दृष्ट्यादौ प्रकृतेः तुरुषात्परम् एवं ध्यायति योगिनां वरस्वाहा नमो व्रातपतये नमो गणपतये नमः प्रभवतये नमस्ते अस्तम्भोगाय गन्ताय विघ्नविनाशिने श्रीवरदमूर्तये नमो ओम लम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मा च नित्यं स्वाहा व्रतं वच्मि सत्यं वच्मि स्वाहा अवत्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुजानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवदोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् स्वाहा त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि स्वाहा सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्वो तिष्ठति सर्वं जगदिदं त्रैलमेष्यति सर्वं जगदिदं वै प्रत्येति त्वं भूमिरापणोलभः त्वं चत्वारिवाक्पदानि स्वाहा त्वं गुणत्रयातीतः त्वं देहत्रयातीतः कालत्रयातीतः त्वं मूलाधारे स्थितो नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनोऽध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं नमस्त्वं ब्रह्मभूर्भुवस्वरों स्वाहा गणाधिं परमोच्चार्य वर्णाधिं तदनन्तरम् अनुस्वारः प्रतरः अर्धेन्द्रसिद्धं तारेणर्थम् एतत्त्वमनस्वरूपं गकारः पूर्वरूपम् अकारमध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादसन्धानं संहितासन्धिः सैजागणेशविद्या
गणगर्जिः कृष्णायत्रीछन्दः गणपतिर्देवता ॐ गणपतये नमः स्वाहा एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् स्वाहा एकदन्तचतुर्हस्तं पादमं गुरुधारणं वरदवरदं हस्ते निर्भयाणं मुखधरं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तान्धालिप्ताङ्गं रक्तपुष्पैः स्फूरितं भक्तानुकम्बिनं देवं जगत्कारणमच्युतम् आविर्भूतश्चाभिकृते पुरुषात् परम् एवं ध्यायति योनित्यं सुयोगी योगिनां वरस्वाहा नमो गणपतये नमो गणपतये नमो प्रमथपतये नमस्ते सम्बोधराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः स्वाहा ओम लम नमस्ते गणपतये तुम्हें प्रत्यक्षात्मसि तुम्हें केवलं कर्तासि तुम्हें केवलं भर्तासि तुम्हें केवलं भर्तासि तुम्हें सर्वफलमिदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं स्वाहा प्रथममस्मि सत्यमस्मि स्वाहा अवत्वमाम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमोशिष्यम् अवपश्चात्ताद् अवपुरस्ताद् अवोत्तरात्ताद् अवदक्षिणात्ताद् अवोर्ध्वात्ताद् अवाधरात्ताद् सर्वतोमाहं पाहि पाहि समन्तात् स्वाहा त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयो स्वाहा सर्वं जगदं तत्तो जायते सर्वं जगदं तत्तिष्ठति सर्वं जगदं त्रैलेमेश्वरि सर्वं जगदं त्रय प्रत्येति त्वं भूमिनापौर्णोऽनुभः त्वं चत्वारि वाक्तानि स्वाहा त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थितो नित्यं त्वं शक्तित्रयात्मकः त्वायोगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरों स्वाहा गणादीं पूर्वोच्चार्य वर्णादीन्द्रनन्तरम् अनुस्वारः परतरः अर्धेन्द्रसितं तारेणर्धम् एतत्त्वमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादसन्धानं संहिता सन्देः सैषा गणेश विद्या गणगर्जिः गायत्रीशब्दः गणपतिर्देवता ॐ तं गणपतये नमः स्वाहा एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् स्वाहा एकदन्तं चतुर्हस्तं पादमं गुरुधारणं वरदं हस्ते निर्भयाणं मूर्छध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुभोजितं भक्तानुकम्पितं देवं जगत्कारणमच्युतम् आविर्भूतनुष्यादो प्रकृते पुरुषात् परम् एवं ध्यायति योगिनां स्वाहा नमो व्रातपतये नमो गणपतये नमो प्रमथपतये नमस्ते सम्बोधराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः स्वाहा ओम लम नमस्ते गणपते त्वमेव प्रत्यक्षमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं भर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं स्वाहा अर्थं वच्मि सत्यं वच्मि स्वाहा अवत्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोसानमोशिष्यम् अवपश्चात्ताद् अवपुरस्ताद् अवोत्तरात्ताद् अवदक्षिणात्ताद् अवोर्ध्वात्ताद् अवाधरात्ताद् सर्वतोमाहं पाहि पाहि समन्तात् स्वाहा त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि स्वाहा सर्वं जगदं तत्तो जायते सर्वं जगदं तत्तो तिष्ठति सर्वं जगदं त्रैलेमेश्वरि सर्वं जगदं त्वयि प्रत्येते त्वं भूमिरापौर्णोऽनुभः त्वं चत्वारि वाक्तानि स्वाहा त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थितो नित्यं त्वं शक्तित्रयात्मकः त्वा योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरों स्वाहा गणादीं पूर्वमुच्चार्य वर्णादीं तदनन्तरम् अनुस्वारः प्रतरः अर्धेन्द्रसितं तारेणर्धम् एतत्त्वमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारस्यान्त्यरूपं बिन्दुरुत्तररूपं नादसन्धानं संहिता सन्धेः सैषा गणेश विद्या गणगर्जिः गायत्री छन्दः गणपतिर्देवता ॐ गणपतये नमः स्वाहा एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् स्वाहा एकदन्तं चतुर्हस्तं पादमं गुरुधारणं वरदं हस्ते निर्भयाणं मूर्खध्वरं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुभोजितं भक्तानुकम्पितं देवं जगत्कारणमच्युतम् आविर्भूतदृष्ट्यादो प्रकृते पुरुषात् परम् एवं ध्यायति योनित्यं सुयोगी योगिनां वरस्वाहा नमो व्रातपतये नमो गणपतये नमो प्रमथपतये नमस्ते सम्बोधराय एकदन्ताय विघ्नविनाशिने श्रीवरदाय श्रीवरदमूर्तये नमो नमः स्वाहा ॐ लं ओम लम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं स्वाहा ऋतं वच्मि सत्यं वच्मि स्वाहा
అవత్వం మాం అవవక్తారం అవశ్రోతారం అవదాతారం అవధాతారం అవానోచానమవశిష్యం అవపశ్చాత్తాత్ అవపురస్తాత్ అవోత్తరాత్తాత్ అవదక్షిణాత్తాత్ అవచోర్ధ్వాత్తాత్ అవాధరాత్తాత్ సర్వతో మాం పాహి పాహి సమంతాత్ స్వాహా త్వం వాంగ్మయస్త్వం చిన్మయః త్వమానందమయస్త్వం బ్రహ్మమయః త్వం సచ్చిదానందాద్వితీయోసి త్వం ప్రత్యక్షం బ్రహ్మాసి త్వం జ్ఞానమయో విజ్ఞానమయోసి స్వాహా సర్వం జగదిదం త్వత్తో జాయతే సర్వం జగదిదం త్వత్తస్థిష్ఠతే సర్వం జగదిదం ద్వైలయమేష్యతే సర్వం జగదిదం ద్వయ ప్రత్యేతే త్వం భూమిరాపో నలో నిలో నభః త్వం చత్వారి వాక్పదాని స్వాహా త్వం గుణత్రయాతీతః త్వం దేహత్రయాతీతః త్వం కాలత్రయాతీతః త్వం మూలాధారే స్థితోసి నిత్యం త్వం శక్తిత్రయాత్మకः త్వాం యోగినో ధ్యాయంతి నిత్యం త్వం బ్రహ్మా త్వం విష్ణుస్త్వం రుద్రస్త్వమింద్రస్త్వమగ్నిస్త్వం వాయుస్త్వం సూర్యస్త్వం చంద్రమాస్త్వం బ్రహ్మభూర్ భూర్భువస్వరోం స్వాహా గణాధిం భూరముచ్చార్య వర్ణాధిం తదనంతరం అనుస్వారః పరతరః అర్ధేందులసితం తారేణ రుద్ధం ఏతవ వనస్వరూపం దకారః పూర్వరూపం అకారో మధ్యమరూపం అనుస్వారశ్చాంత్యరూపం బిందురుత్తరరూపం నాగస్సంధానం సంహితా సంధిః శైశాయనేతి విద్యా గణకర్షిః నిష్కృద్గాయత్రే ఛందః గణపతిర్దేవతా ఓం గం గణపతయే నమః స్వాహా ఏకదంతాయ విద్మహే వక్రతుండాయ ధీమహి తన్నో దంతిః ప్రచోదయాత్ స్వాహా ఏకదంతం చతుర్హస్తం పాశమంకురధారిణం వృదం చ వరదం హస్తేర్విభ్రాణం మూలగధ్వరం రక్తం లంబోదరం శూర్పకర్ణకం రక్తవాససం రక్తగంధాల్లిప్తాంగం రక్తపుష్పై సుభోజనం భక్తానుకంబినం దేవం జగత్కారణమస్కరం ఆవిర్భూతృశ్చాదో ప్రకృతే పురుషాత్పరం ఏవం ధ్యాయతి యో నిత్యం స యోగే యోగినాం వర స్వాహా ఓం నమో ప్రాజపతయే నమో గణపతయే నమః ప్రమథపతయే నమస్తే అస్తు లంబోదరాయ ఏకదంతాయ విఘ్న వినాశినే శివసుతాయ శ్రీరమూర్తయే నమో నమః స్వాహా ఓం భద్రం కర్ణేభిः శృణుయామ దేవాः భద్రం పశ్యేమాక్షిభిరేత్రాः స్థిరేరంగైస్తుష్టురాగుంసస్తనోభిः విషేమదేవహితంగదాయుः స్వస్తి नीन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ओम शान्ति शान्ति शान्तिः महागणाधिपतय इदं नमः ओम श्रीं ह्रीं स्वाहा ओम श्रीं ह्रीं क्लीं स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गं स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे स्वाहा स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे హలో చెక్ వన్ హలో హలో
హలో హలో హలో హలో హలో హలో Hello, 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 check, hello. Hello. భక్తులకు స్వాగతం సుస్వాగతం చెక్. హలో. కార్యక్రమాలు ఉదయాన ప్రారంభమైనటువంటి కార్యక్రమాలు శ్రీ ఈశ్వరీ పీఠం ధార్మిక సేవా సమితి మహావిద్య పురస్సర శతచండీ సహిత సుదర్శన మహాయాగం ఉదయం జరిగింది. మరి ఇప్పుడు లోక కళ్యాణార్థం అందరూ కూడా బాగుండాలంటూ సహస్ర మోదక గణపతి హోమం ఇప్పుడు సంపూర్తి జరిగింది. వేద మంత్రాల మధ్య బ్రాహ్మణోత్తములందరూ కూడా సర్వే జన సుఖినో భవతు అంటూ అందరూ కూడా బాగుండాలి అంటూ జరిగినటువంటి అద్భుతమైనటువంటి హోమ కార్యక్రమాలు మనం బోరుపల్లో ఎప్పుడు కూడా కని విని ఎరగని రవిశర్మ గారు ఈశ్వరి పీఠం మరి వారి ధార్మిక తత్వవేత్త వారి ఆధ్వర్యంలో నిర్వహిస్తున్నటువంటి కార్యక్రమాలు వారు ఏది ఎవరితో కూడా ఏమీ ఆశించకుండా మరి స్వచ్ఛందంగా అద్భుతమైనటువంటి కార్యక్రమాలు నిర్వహిస్తున్నటువంటి ఆ రవిశర్మ గారికి మనమంతా కూడా శుభాకాంక్షలు అందజేస్తూ ఈరోజు ఉదయం ప్రారంభమైనటువంటి కార్యక్రమాల పట్టిక శ్రీ ఈశ్వరి పీఠం ధార్మిక సేవా సమితి బోరుపల్లి వారి ఆధ్వర్యంలో ఈరోజు 4వ తారీఖు నుండి 8వ తారీఖు మటుకు మహావిద్య పురస్సర శతచండీ సహిత సుదర్శన మహాయాగం నిర్వహించబడుతుంది. అదేవిధంగా ప్రతిరోజు కూడా నవగ్రహ జపాలు, సుదర్శన చండీ మూల మంత్ర జపాలు, చండీ పారాయణాలు జరుగుతాయి. అదేవిధంగా సహస్ర కుంకుమార్చనలు కూడా ఆడపడులతో జరిపించడం జరుగుతుంది. అందరూ కూడా ఈ కార్యక్రమంలో ప్రత్యక్షంగా పరోక్షంగా పాల్గొని ఈ కార్యక్రమాన్ని అంతా కూడా దిగ్విజయపరుస్తారని కోరుకుంటూ అందరికీ సుస్వాగతం శుభస్వాగతం. దయచేసి
ఇది మనందరి కోసం చేస్తున్నటువంటి కార్యక్రమం కాబట్టి విరాళాలు మరి ఆ తీర్చిన విధంగా ఆ పరమేశ్వరుడికి ఆ చండిక అమ్మవారికి సర్వేజన స్థితిలో అంటూ మనమంతా కూడా ఒక్కొక్కళ్ళం ఒక్కొక్క చెయ్యేస్తూనే ఇలాంటి సనాతన ధర్మ కార్యక్రమాలు నడుస్తాయి. కాబట్టి మీకు తీర్చిన విధంగా విరాళాలు కూడా ప్రకటించవచ్చు. ఆ విధంగా ముందుకు సాగిపోదామని తెలియజేస్తూ అందరూ బాగుండాలి, అందరూ మనం ఉండాలంటూ నిర్వహించేటువంటి ఈ అద్భుతమైనటువంటి కార్యక్రమం కొద్ది నిమిషాల్లో మరి ఈరోజు సాంస్కృతిక కార్యక్రమాల రోజుగా మీ అందరి ముందుకు రాబోతుంది.